चालू कर दो। कांताराचर्य कमला कोटि कामे कृपादा भोजन भाजन नखेन्दु छविलव विभवा कापगम्यातिशोरी भूति गंभीर लीला माधुर्योजिमृदांगी मयि किमपि कृपारङ्गमङ्गी करोतु। कलिन्दगिरिनन्दिनी पुलिनमालती मन्दिरे प्रविष्टवनमाल्याललितकेलिलोले प्रतिक्षणसमद्गाद्भुतरसैकलीलानिधे निधेहि मयि राधिके तव कृपातरङ्गच्छदाम्। यशास्त्रे बत किङ्करीषु वपुषा चाटुनिवृन्दारवि गन्धर्व कुरुते तवैव किमपि प्रसादोत्सवम् सान्द्रानन्दगणानुरागलहरी निस्यन्दिपादाम्बुज द्वन्द्वे श्रीवृषभानुनन्दिनि सदा वन्दे तव श्रीपदम्। यजापसकृदेव गोकुलपतेराकर्षकास्तक्षणा यत्र प्रेमवतां समस्तपुरुषार्थेषु स्फुरेतुच्छता यन्नामाङ्कितमन्त्रजापनपरा प्रीत्या स्वयं माधव श्रीकृष्णोऽपि तदद्भुतं स्फुरतु मे राधेति वर्णद्वयम्। कालिन्दीतटकुञ्जमन्दिरगतो योगीन्द्रवाद्यत्पद ज्योतिर्ध्यानपरः सदा जपति यां प्रेमासुपूर्णो हरि। केनाप्यद्भुतमुल्लसद्रतिरसानन्देन सम्मोहित साराधेति सदा हृदि स्फुरतु मे विद्यापराध्यक्षरा। देवानामत भक्तमुक्तसुहृदामत्यन्तदूरं च यत् प्रेमानन्दरसं महासुखकरं सोच्चारितं प्रेमत प्रेम्णा कर्णयते जपत्यथ मुदा गायन्त्यथालि स्वयं जल्पत्यश्रुमुखो हरिस्तदमृतं राधेति मे जीवनम्। यावाराधयति प्रियं व्रजमणि प्रौढानुरागोत्सवै संसीदन्ति यदाश्रयेण हि परं गोविन्द सख्योत्सुका यत्सीदि परमापदैकरसवत्याराधना तेनुसा श्रीराधा श्रुतिमौलिशेखरलता नाम्नी मम प्रियताम्। गात्रे कोटितरे छवि प्रविततानन्दछवि श्रीमुखे बिम्बोष्टे नवविद्रुमछवि करे सपल्लवैकच्छवि हेमाम्भोरुहकुड्मलच्छवि कुचद्वन्दे रवीन्द्रेक्षणम् वन्दे तन्नवकुञ्जकेलि मधुरं राधाविधानं मह। मुक्ता पङ्क्ति प्रतिमदसना चारुबिम्बातरोषि मध्ये श्यामा नवनवरसावर्तगम्भीरनाभि वीणा श्रोणिस्तरुमुनेशलावण्यसिन्धुर् वैदग्धीनां किमपि हृदयं नागरी पातु राधा। स्निग्धा कुञ्चितनीलकेशि विदलद्बिम्बोष्टि चन्द्रानने हेलाखञ्जनगञ्जनाक्षि रुचिमान् नासाग्रमोक्ताबले पीना श्रोणितनुस्तरिस्तनतटी वृत्तचटाद्यद्भुते राधे श्रीभुजवल्लि चारुवलये स्वरूपमादिस्फुरु लज्जान्तपटमालशय्यरचितस्मायत्प्रसूनाञ्जलो राधाङ्गे नवसङ्गधाम्नि ललित प्रस्तावने यौवने श्रोणी हेमवरासने स्मरणितेनाध्यासिते मोहनम् लीलापाङ्गविचित्रताण्डवकला पाण्डित्यमोन्मीलति सालावण्यचमत्कृतिर्नववयो रूपं च तानुमोहनम् तथा केलिकलाविलासलहरी चातुर्यमाचर्यभू नो किञ्चित्कृतमेव यत्र नन्दिर्नागो न वा सम्भ्रमो राधा माधवयो सकोऽपि सहज प्रेमोत्सव पातु वा। एषा वितरति नवोदारगाढानुरागान् मेघश्यामो मधुर मधुरानन्दमूर्तिर्मुकुन्द वृन्दाटव्यां सुमहिम चमत्कारकारिण्यो किम् तानि प्रेक्षाद्भुतरसनिधानानि राधापदानि बलानि किमपि परिरम्भाधर सुधा निपीय प्रोलिख्य प्रकरण करेण स्तनभरम् ततो निवीनस्ते रसिकमणिना त्वत्करधृति कदा कुरुचित्रे भवतु मम राधेनुनयनम् करान्ते पत्रालिं किमपि कुचयो कर्तुमुचितम् पदं ते कुञ्जेषु प्रियमभिसरन्त्याविश्रुतौ दृशौ कुञ्जच्छिद्रैस्तव निवृतकेलिं कलयितुम् यदा वीक्षे राधे तदपि भविता किं शुभदिनम् रहो गोष्ठीं श्रोतुं तव निजवितेन्द्रेण ललिताम् करे धृत्वा त्वां वानवरमण तल्पे घटयितुम् कथामार्दस्रस्तं कचभरमतो संयमयितुम् विहत्याश्रीराधे मम किमधिकारो सवरसम् वृन्दारभ्यां नवनवरसानन्दपुञ्जे निकुञ्जे गुञ्जभृङ्गी कुलमुखरिते मञ्जु मञ्जु प्रहासे अन्योन्यक्षेपणनिचयनप्राप्तसङ्गोपनाद्ये क्रीडाश्रीयादर्शिकमिथुनं क्लिप्तकेली कदम्बम् रूपं शारदचन्द्रकोटिवदने धम्मिलमालिस्रजा मामोदयविकलीकृतालिपटले राधे कदात्यद्भुतम् ग्रीवेयोज्ज्वलकम्बुकण्ठि मृदुदोर्वलिचलत्कङ्कणे भिक्षे पट्टदुकूलवासिनि रणान् मञ्जीरपादाम्बुजे इतो भयमितस्तपाकुलमितो यशस्त्रीहितो हिनस्तकलामपि सखी निवासस्त्वया सकलमुदीरितं सुबहुमोहनं काङ्क्षया कथं कथमहेश्वरी प्रहसिते कदा मेधसे श्यामे चारुतानि कुर्वति सहालापन्पणे त्रिमया गृहाणे च दुकूलपल्लवमहो हुङ्कृत्य मां द्रक्ष्यसि बिभ्राणे भुजवल्लिमुल्लसितया रोमास्रजालं कृता दृष्ट्वा तां रसलीनमूर्तिमथ किं पश्यामि हास्यं तत् अहो रसिकशेखर स्फुरति कोऽपि वृन्दावने निकुञ्जनवनागरी कुशकिशोरकेली प्रिय करोतु सकृपां सखी प्रकटपूर्णनृत्योत्सवो निज प्रियतमापदे रसमये ददातु स्थितिम् विचित्रवरभूषणो जलदुकूलसत्कञ्चुकैः सखी विरति भूषिता तिलकगन्धमालैरपि स्वयं स सकला कला सुखशलीकृता न कला सुरासमधुरोत्सवे किमपि वेशयन् स्वामिनि कदा सुमणिकिङ्गिणी बलनूपुर प्रोलसन् महामधुरमण्डलाद्भुतविलासरासोत्सवे अपि प्रणयिनो बृहद्भुजकृत्कण्ठ्यो वयम् परं निजरसेश्वरी चरणलक्ष्मवीक्षामहे यद्गोविन्द कथा सुधारसहृदे चेतो मया चिन्तितम् यद्वा तद्गुणकीर्तनार्चन विभूषातिर्दिनां प्रापितम् यदा प्रीतिरकाय तत्प्रियजने स्वायन्तकीतेयमे गोपेन्द्रात्मज जीवन प्रणयनी श्रीराधिका तुष्यतु रहो दास्यं तस्या किमपि वृषभानोर्व्रजवरि यसा पुत्र्या पूर्ण प्रणय रसमूर्ते यदि लभे तदा नः किं धर्मे किमसुरगणे किं च विधिना किमीशेन श्यामं प्रियमिलनयत्नैरपि च किम् चन्द्रासे हरिणाक्षि देवि सुनसे सोनाधरे सुस्मिते चिल्लाक्ष्मी भुजवल्लिकम्बुरुचिराग्रीवे गिरीन्द्रस्तनि भाञ्जान्माद्यबृहन्नितम्बकदली खण्डोरुपादाम्बुज प्रोन्मीलन्नकचन्द्रमण्डलि कदा राधे मया राध्यसि। राधा पाद सरोज भक्तिमचलामुद्वीक्ष्य निश्चयितवाम् प्रीतः स्वं भजतोऽपि निर्भर महाप्रेम्णाधिकं सर्वशः आलिङ्गत्तत चुम्बति स्ववदना ताम्बूलमाशीर्वयेत् कण्ठे स्वं वनमालिकामपि मम नस्य कदा मोहनम् लावण्यं परमाद्भुतं रतिकला चातुर्यमात्यद्भुतम् कान्ति कापि महाद्भुता वरतनोर्लीला गति चाद्भुता द्विभाङ्गी पुनरद्भुताद्भुततमा यस्यास्मितं चाद्भुतम् सा राधाद्भुतमूर्तिरद्भुतरसं दास्यं कदा दास्यति। भ्रमत्रिपुटिसुन्दरं स्फुरति चारुबिम्बाधरं गृहे मधुरहुङ्कृतं प्रणयकेलिकोपाकुलं महारसिकमौलिना सभयकौतुकं वीक्षितं स्मरामि राधिके रतिकलासुखं श्रीमुखम् उन्मीलन्मुकुटच्छटा परिलसद्दिक्चक्रवालं स्फुरत् केयूराङ्गदहार कङ्कणघटा निर्धुतरत्नच्छवि श्रोणी मण्डल किङ्कणी कलरव मञ्जीर मञ्जुध्वनि श्रीमत्पाद सरोरुहं भज मनो राधाविधानं मह श्यामा मण्डल मौलि मण्डल मणि श्यामानुराग स्फुरत् द्रुमोद्वेव विभाविताकृतिरहो काश्मीर गौरच्छवि साती मोन्मदकामकेलितरला मां पातु मन्दस्मिता मन्दार द्रुमकुञ्ज मन्दिरगता गोविन्द पाटेश्वरी उपासचरणाम्बुजे वृजभृतां किशोरी गणे महद्भिरपि पुरुषैः परिभावभाव्योत्सवे अगाधरसधामिनी स्वपद पद्म सेवा विदो विदेयि मधुरोज्ज्वलामिव कृतिं ममाधीश्वरी आनम्रानन चन्द्रमीलित दिगापाङ्गच्छटामन्तरम् किञ्चिदर्शि शिरोवगुण्ठन पटां लीलाविलासावधिम् उन्नीयालकमञ्जरी कररुहेरालक्ष्य सन्नागर सङ्गे गन्तव राधिके सखिता लोकं कदा लोकै राका चन्द्रो वराको यदनुपमरसानन्द कन्दाननेन्दो मातृकस्यानुतोऽपि यस्या श्रोणाधरश्रीविद्युतनवसुधा माधुरी सारसिन्धु सा राधा कामबाधा विदुरमधुपति प्राणदा प्रियताम्ना राधानेक विचित्र चन्द्र उदित प्रेमामृत ज्योतिषा बीचिभिः परिपूरयेत गणित ब्रह्माण्ड कोटिं यदि वृन्दारण्य निकुञ्ज सीमनि तदा भास परं लक्ष्यति भावेनैव यदा तदेव तुलये राधे श्रीमुखम् कालिन्दी कुलकल्पद्रुमनिलया प्रोल्लसत्केलिकन्दा वृन्दाटव्या सदैव प्रकटरहो वल्लभी भावभव्या भक्तानामृत सरोज मधुर रससुधा सन्धिपादारविन्दा आनन्दाकृतिर्न स्फुरति प्रेमलक्ष्मीर्मन्दा शुद्ध प्रेमैकलीला निधिरः महातङ्कमङ्कस्थिते च कृष्णे माधुर्यमूर्ति प्राणालिकोटे निराजत पदमा माधुरे माधवेन श्रीराधामुगाधामृतरसवरिते करे दासे विशिञ्चित् वृन्दारण्य निकुञ्ज सीमसु सदा स्वानङ्गरङ्गोत्सवे मादाद्यद्भुत माधवाधर सुधा माद्रीक संसाधने गोविन्द प्रिय वर्ग दुर्गम सखी वन्दे रणालक्षिता दास्यं दासति मे कदानुकृपया वृन्दावनाधीश्वरी मल्लिकामणिबद्ध चारुकवरं सिन्दूररेखोलसत् श्रीमन्तं नवरत्नचित्रतिलकं गण्डोलसत्कुण्डलम् निष्कग्रीवमुदारहारमरुणां बिभ्रद्दुकूलं नवम् विद्युत्कोटिनिभं स्मरोत्सवमयं राधाख्यमीक्षेमः प्रेमोल्लासैकसीमा परमरसचमत्कारवैचित्र्यसीमा सौन्दर्यसैकसीमा किमपि नववयो रूपलावण्यसीमा। लीला माधुर्य सीमा निजन परमोदाय वात्सल्य सीमा साराधा सौर्य सीमा जयति रति कला केली माधुर्य सीमा यशातः सुकुमार सुन्दर पदोन्मीलन नगेन्दु छटा लावण्ये कलवोपजीव सकल श्यामामणि मण्डलम् शुद्ध प्रेम विलास मूर्तिरधिकोन्मीलन महामाधुरी धारा सार दुरीन केली विभवा साराधिका मे गति कलिन्दगिरि नन्दिनी सलिल बिन्दु सन्दोहवी मृदुद्गतिरति श्रमं मिथुनमद्भुत क्रीडया अहन्तरसतुन्दिरा भ्रमर वृन्द वृन्दाटवी निकुञ्जवर मन्दिरे किमपि सुन्दरं नन्दति या कोशेन्दीवर विकसिता मन्दहेमारविन्दम् श्रीमन्यस्यन्दनरसान्दोलिकन्दर्पकेलि बृन्दारण्ये नवरससुधा सन्धिपादारविन्दम् ज्योतिर्दन्दम् किमपि परमानन्दकन्दम् चकास्ति ताम्बूलं क्वचित् अर्पयामि चरणो संवाहयामि क्वचित् मालागे परिमण्डले क्वचिदहो संवीजयामि क्वचित् कर्पूरादिसुवासितं क्वच पुनः सुस्वादुताम्बोमृतम् पायामेव गृहे कदा खलु भजे श्रीराधिका माधवो रत्नगोचलदुज्ज्वलामृतरस प्रेमैकपूर्णाम्बुधि लावण्येकसुधानिधि पुरुकृपा वासर्यसाराम्बुधि तारुण्यप्रथम प्रवेश विलस माधुर्य साम्राज्यभू गुप्त कोऽपि महानिधिर्विजयते राधारसे कावधि यस्सा स्फुरत्कमणिज्योतिरेखच्छटाया साङ्गा प्रेमामृतरसमहासिन्धुकोटिर्विलास सा चेद्राधारसे कृपादृष्पादकदाचित् मुक्तिस्तुति भवति प्राकृत श्री तदा वृन्दारण्ये मधुर मधुरानन्द रसदि ईश्वर्या केली भवन नवकुञ्जानि मृगये कदा श्रीराधाया पदकमलमादिकलयति परिवारे चेतो मधुकर मदिरं मदयिता राधा केली निकुञ्ज वीथिषु चरन् राधा विदामुच्चरन् राधायानुरूपमेव परमं धर्मे रसे नाचरन् राधाया चरणाम्बुजं परिचरन् नानोपचारिर्मुदा करिष्यां परिचरन् नाचर्यचर्याचरन् यातायात शतेन सङ्गमितयोरन्यो न वाक्रोलसत् चन्द्रालोकन सम्प्रभूत बहुलानङ्गाम्बुधी शोभयो अन्तर्कुञ्जकुटीरतल्पगतयो निर्वादभवत् क्रीडयो राधा माधवयो कदानुशृणुयां मञ्जीर काञ्ची ध्वनिम् अहो भुवन मोहनं मधुर माधवी मण्डपे मधुत्सव समत्सुखं किमपि नीलपीतच्छवि विदगन्धमिथुनं मदमदयितरं मदीयं मनः राधा नाम सुधारसं रसयितुं जिह्वास्तु मे विह्वला पादो तत्पदकाङ्किता सुचरतां वृन्दाटवी वीथिषु तत्कर्मेव करोतु हृदयं तस्यापदं ध्यायतात् तद्भावोत्सवतः परं भवतु मे तत्प्राणनाथेरति मन्दीकृत मुकुन्द सुन्दर पद द्वन्द्वारविन्दामल प्रेमानन्दममन्दमिन्दु तिलकादुन्मादकन्दर्परम् राधा केलिकतारसाम्बुलिचलद्वीचिमिरान्दोलितम् वृन्दारण्य निकुञ्ज मन्दिर वरालिन्दे मनो नन्दतु राधा नामेव कार्यं साधनाधीश कोटि राधा पद कमल सुधा सत्पुमाधाग्र कोटि राधा पादाब्ज लीला भुवि जयति सदा मन्द मन्दार कोटि श्री राधा किङ्करीणां लुटति चरणयोरद्भुता कोटि। मितो भङ्गी कोटि प्रवहदनुरागामृतरसो तरङ्ग भ्रूभङ्ग सुहित बहिराभ्यन्तरमौ मलापूर्णनेत्रं रचयति विचित्रां रतिकला विलासं कुञ्जे जयति नवकैशोरमिथुनम् काचिद् वृन्दावन नवलता मन्दिरे नन्दसूनो परिरम्भनिष्पदं गात्री दिव्यानन्दाद्भुतरसकला कल्पयन्ता विलासे सान्द्रानन्दामृतरसकला प्रेममूर्ति किशोरी न जामि ते लोकं न च निगमजातं कुलपरम् परां मानो जानात्यहं न सतां चापि चरितम् रसं राधाया मा भजति किल भावं व्रजमणु रहस्येतदस्यस्थितिरपि न साधारणगति ब्रह्मानन्दैकपादा कतिचन भगवद्वन्दनानन्दमत्ता केचित् गोविन्द सख्या जन्म परमानन्दमन्ये सुरन्ते श्रीराधाकिङ्करीणां कपिलसुखचमत्कारसारेकसीमा तत्पादाम्भोजराजनकमणिविलस ज्योतिरेकच्छटाभि न देवे ब्रह्मादे न खलु हरिभक्ते न सुहिता निवीर्यवे राधा मधुपतिरहस्यं सुविदितम् तयोर्दासी भूत्वा तदुपचितकेलीकसमये दुरन्ता प्रत्याशा हर हर दृशोर्गोचरयितुम् त्वयि श्यामे नित्ये प्रणयिनि विदग्रे रसनिधौ प्रिये भूयो भूय सुदृढमतिरागो भवतु मे इति पृष्ठेनोक्ता रमण मम चित्ते तव वचो वदन्तीति स्मेरा मम मनसि राधा विलसतु सदानन्दं वृन्दावन नवलता मन्दिरवरे समन्दे कन्दर्पोन्मदरति कला कौतुकरसम् किशोरं तज्ज्योतिर्युगलमतिघोरं मम भवम् ज्वलज्वालं शीते स्वपदमकरन्दे शमयतु उन्मीलं नवमल्लिकां विलसद्धम्मिलवारि बृहत् शोणीमण्डलमेकलाकलरवे सिञ्चित् समाञ्जीरिणि केयूराङ्गदकङ्कणावलिलसद्वल्लिदीप्तिचटे हेमाम्भोर्वकुड्मलस्तनिकला राधे मया प्रियसे अमर्यादोन्मील सुरतरसपीयूष जलधि सुधाकेरुशृङ्गैरिव किमपि दोलायिततनु स्फुरन्ति प्रेयोऽङ्के स्फुटकनकपङ्केरुहमुखि सखीनां नो राधे नयन सुखमादास्यसि कदा क्षरन्तीव प्रत्यक्षरमनुपमा प्रेम जलधिं सुधाधारावृष्टिरिव विदधते श्रोत्रकुटयो रसादासमृद्वे परमसुखदा शीतलतरा भवित्री किं राधे तव सह मया कापि सुखदा अनुलेख्यानन्तानपि सदपराधान् मधुपतिर्महाप्रेमावेशस्तव परमदेयं विमृशति तवैकं श्रीराधे गृणत इह नामामृतरसम् महिम्ना कसीमां स्पृशति तव दास्यैकमनसाम् कर्पूरपूरम् प्रियतममुखचन्द्रोद्वेन ताम्बूलखण्डम् गणपुलककपोला स्वाजयन्ते मदासेर्पयतु किमपि दासी वत्सला कर्हि राधा सौन्दर्यामृतराशिरद्भुतमहालावण्यलीलाकला काले देवरवीचिदम्बरपरिस्फुरत्कटाक्षछवि सा कापि स्मरकेलिकोमलकला वैचित्रकोटिस्फुरत् प्रेमानन्दगणाकृतिर्दिशतु मे दास्यं किशोरीमणि। दुकूलमति कोमलं कलय देव कौसुम्भकम् निबद्धवधु मल्लिका ललितमाल्लधं मिल्लकम् बृहत्कटिकटस्फुरन्मुखरमेकलालङ्कृतम् कदानुकलयामि तत्कनकचम्पकाभं कदा रासे प्रेमोन्मदरस विलासेऽद्भुतमयि दिशोन्मदे भाजन मधुपति सखी वृन्दवलय मुदान्त कान्तेन स्वरचित महालास्य कलया निषेवे नृत्यन्ति व्यजन नवताम्बूल सकले पश्यमर्पटवासे प्रेम सीमा विकासे मधुर मधुर हासे दिव्य भूषा विलासे पुलकित संबलद् बाहुपासे ललित रासे करि राधामुपासे यदि कनक सरोजं कोटि चन्द्रासुपूर्णं नव नव मकरन्द सन्धि सौन्दर्य धाम भवति लसित चञ्चल खञ्जन गन्धमास्यं यदपि मधुरहास्यं दत्तदासन्नतस्य सुधाकरं मुदाकरं प्रतिपदस्फुरन् माधुरी धुरेण नवचन्द्रिका जलधि रुधिरां राधिके अतृप्तारिलोचनाद्वय चकोरपेयं कदा रसाम्बुधि समुन्नतं मदन चन्द्रमीक्षेण अङ्ग प्रत्यङ्गरिङ्ग मधुरधर महाकीर्ति पीयूष सिन्धो रिन्दो कोटिर्विनन्दद वदन मधुमलालोल नेत्रं ददक्या राधाया सुकुमाराद्भुत ललित तनो केलि कल्लोल लीला मानन्द सन्द्रीणा प्रणय रसमयान् किं विगाहे प्रवाहान् मत्कण्ठे किं न करसि कया दत्त राजोऽस्मिनाहं मे क्रीडा कुरुकुचतटे पूतनानाहमस्मि एतं कीरेरनुकृतवचन सङ्गताया प्राप्तं सुश्रे तव सखि कदा केलिकुञ्जे मृजन्ति जाग्रत् स्वप्न सुषुप्ति सुकृत मे राधापदाचटा वैकुण्ठे नरके तव मम गतिर्नानास्तु राधा विना राधा केलि कथा सुराम्बुधि महाबीजेभिरान्दोलितम् कालिन्दी तटकुञ्ज मन्दिर वरालिन्दे मनो विन्दतु अलिन्दे कालिन्दे तटनवलता मन्दिर गतिरतामर्दद्भुत श्रमजलभरा पूर्णवपुषो सुखस्पर्शे नामीलत नयनयो शीतमधुलं कदा कुर्यां सन्विजनमहाराधामुरविदो क्षणं मधुरगानदर्शनं मन्द हिन्दोलतम् क्षणं कुसुम वायुतः सुरत केलि शिल्पी क्षणम् अहो मधुर सदृश प्रणय केलि वृन्दावने विदग्ध वरुणाकरी रसिक शेखरो खेलता आद्य श्याम किशोर मौलिरः प्राप्तो रजान्यामुखे नीता तां प्रक्रिय सहसानि पाटवीं प्राविशत् श्रोष्ये तल्पमिलन् मारति भये प्राप्ते चित्कारितम् तद्वीचा सुखतर्जनं किमु हरे स्वस्त्रोतरं रासितम् श्रीमद् राधे मधुरं श्री यशोदा कुमारी प्राप्ते कैशोरमतिरसादलसे साधु योगम् एतं बाले मदसि तदया नित्यलीला वयस्त्री जाता वेशात् प्रकट सहजा किन्नु दृश्या किशोरी एकं काञ्चन चम्पक छवि परं नीलाम्बुद श्यामलं कन्दर्पोदरलं तदैकमपरं नैवानुकूलं बहि किञ्चैकं बहुमानभङ्गिरसव चाटूनि कुर्वत् परम् वीक्षे क्रीडनिकुञ्ज सीम्नि तदहो द्वन्द्वं महामोहनम् विचित्ररतिक्रमं प्रमादाकुलं महामदन वेगतो निवृत मञ्जु कुञ्जोदरे और्यमयं पटं मितो मिलितमद्भुतं जयति पीतनीलं मह करे कमलमद्भुतं भ्रमयोर्मितोरसार्पित पुरपुलकदोर्लदाकुलयो सहासरसपेशलं मदकलेन्द्रभङ्गी सदे गतिं रसिकयो स्मरत चारु वृन्दावने खेलन् मुग्धाक्ष्मीनरमणि विद्रुम शोणिभार दीपायामोदरं स्मरकलवकटाटोपवक्षोरुहाय गम्भीरावर्तनाविर्वलरि महाप्रेम पीयूष सिन्धु श्रीराधाया पदाम्बोरुहरिचरणे योग्यतामेव मृग्ये। निच्छेदाभासमानदः निमिषतो गात्रविसंशनादौ चञ्चत्कल्पाग्निकोटि ज्वलितमिव भवेद्बाह्यभ्यन्तरं च गारास्नेहानुबन्धो कथितमिव करोरद्भुता प्रेममूर्त्यो श्रीराधा माधवाख्यं परमीय मधुरं तद्वयं धाम जाने। पदारत्योन्मुक्तं कचबरमहं संयमयिता कदा वा सन्दासे त्रुटितनवमुक्तावलिमपि कदा वा कस्तूर्यास्तिलकमपि भूयो रचयिता निकुञ्जान्तर्वृत्ते नवरतिरणे यौवनमणि किं पुण्यत्र कुण्डीकृतजनपदे धाम्नपि श्रीविकुण्ठे राधा माधुर्यवेत्ता मधुपतिरतन्माधुरीं वेति राधा वृन्दारण्यस्थलीयं परमरसामाधुरीणां धुरीणां तद्वन्द्वं स्वादनीय सकलमपि ततो राधिका किं परिभ्य रसवदन पङ्कजा नवगम्भीरनाभिभ्रमा नितम्बपुलिनोलसरमुखर काञ्चिकादिम्बिनी विशुद्धरसवाहिनी रसिकसङ्गो मदा सदा सुरतरङ्गिणी जयति कापि वृन्दावने अनङ्गनवरङ्गिणी रसतरङ्गिणी सङ्गतां ददत्सुखसुधामये स्वतो नीरदो राधिका। अहो मधुपकाकले मधुर माधवी मण्डपे स्मरसुविदमेदते सुरदसेतुमत्तं महा रोमाली मिनिहात्मजा सुललिते बन्धुक बन्धु प्रभा सर्वाङ्गे स्फुट चम्पका च विरहो नाभिसरशोभना वाक्षोजो सब काल सृजलता सिञ्चापता चुंकृति श्रीराधा हरते मनो मधुपते रन्ने वृन्दाटवी राधा माधवयोर्विचित्र सुरता रम्ये निकुञ्जोदर स्रस्त प्रस्तर सङ्गतैरवपुलां कुर्वीङ्गरागे कदा तत्रैव त्रुटिता स्रजो निपतिता सन्धाय भूय कदा कण्ठे धारितास्मि कृते प्रातः प्रवेश्यामः श्लोकान् प्रेष्टय सोऽङ्कृतान् गृहसुखान् अध्यापयेत् कर्हिचित् गुञ्जाम।